ब्रह्मात्मन्वदसृजता तदकामयता समात्मनापध्येयेति समात्मनापध्येयेति आत्मन्नात्मन्नित्यामन्त्रयता तस्मै दशमगुं हूतः प्रत्यशृणो तस्मै दशमगुं हूतः प्रत्यशृणोत् सदशहूतो भवत् सदशहूतो भवत् दशहूतो हवै नामैषः दशहूतो हवै नामैषः तं वा एतं दशहूतगुं सन्तम् तं वा एतं दशहूतगुं सन्तम् दशहूतेत्याचक्षते परोक्षेण दशहूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै सप्तमगुं हूतः प्रत्यशृणो तस्मै सप्तमगुं हूतः प्रत्यशृणो स सप्तहूतो भवत् स सप्तहूतो भवत् सप्तहूतो हवै नामैषः सप्तहूतो हवै नामैषः तं वा एतं सप्तहूतगुं सन्तम् तं वा एतं सप्तहूतगुं सन्तम् सप्तहूतेत्याचक्षते परोक्षेण सप्तहूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता त्यामन्त्रयता तस्मै षष्टगुं हूतः प्रत्यशृणो तस्मै षष्टगुं हूतः प्रत्यशृणो षड्भूतो भवत् षड्भूतो भवत् षड्भूतो हवै नामैषः षड्भूतो हवै नामैषः तं वा एतं षड्भूतगुं सन्तम् तं वा एतं षड्भूतगुं सन्तम् षड्भूतेत्याचक्षते परोक्षेण षड्भूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता आत्मन्नात्मन्नित्यामन्त्रयता तस्मै पञ्चमगुं हूतः प्रत्यशृणोत् तस्मै पञ्चमगुं हूतः प्रत्यशृणोत् स पञ्चहूतो भवत् स पञ्च
पंचहूतो भवत् पंचहूतो हवै नामैषः पंचहूतो हवै नामैषः तं वा एतं पंचहूतगुंसन्तं तं वा एतं पंचहूतगुंसन्तं पंचहूतेत्याचक्षते परोक्षेण पंचहूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयत आत्मन्नात्मन्नित्यामन्त्रयत तस्मै चतुर्थगुं भूतः प्रत्यशुणो तस्मै चतुर्थगुं भूतः प्रत्यशुणो स चतुर्भूतो भवत् स चतुर्भूतो भवत् चतुर्भूतो हवै नामैषः चतुर्भूतो हवै नामैषः तं वा एतं चतुर्भूतगुंसन्तं तं वा एतं चतुर्भूतगुंसन्तं चतुर्भूतेत्याचक्षते परोक्षेण चतुर्भूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः परोक्षप्रिया इव हि देवाः तमब्रवीत् तं वै मेने तिष्ठगुं भूतः प्रत्यश्रौषीः तं वै मेने तिष्ठगुं भूतः प्रत्यश्रौषीः त्वयैनानाख्यातार इति त्वयैनानाख्यातार इति तस्मान्नुहैनागुं चतुर्होतार इत्याचक्षते तस्मान्नुहैनागुं चतुर्होतार इत्याचक्षते तस्माच्छुश्रूषुः पुत्राणागुं हृद्यतमः तस्माच्छुश्रूषुः पुत्राणागुं हृद्यतमः नेदिष्ठो हृद्यतमः नेदिष्ठो हृद्यतमः नेदिष्ठो ब्रह्मणो भवति नेदिष्ठो ब्रह्मणो भवति य एवं वेद आत्मने नमः य एवं वेद आत्मने नमः ॐ शान्ति शान्ति शान्तिः।